आकाशवाणी दिल्ली। इदानीं भवन्तः शृण्वन्तु वार्ताकारः डॉक्टर लक्ष्मीभट्ट। विषयः अस्ति कालिदास साहित्य परिचय और इसका ऐतिहासिक महत्व। कालिदासस्य परिचयः। महाकविः कालिदासः सरस्वत्या वरदपुत्रः सुरभारत्याश्च शाश्वत शृङ्गारोऽस्ति। कालिदासो विक्रमादित्य राजसभायां नवरत्नमालिका सुमेरु मणिना वा-भूत्। मालविकाग्निमित्र नाटके शुङ्गवंशीयाग्निमित्रस्य नायकत्व स्वीकरणात् ख्रीष्टाब्दारम्भात् प्राक् द्वितीयशताब्दः। निर्गतासु नवाकस्य कालिदासस्य सूक्तिषु प्रीतिर्मधुरसान्द्रासु मञ्जरीष्विव जायते। महाकवेः कालिदासस्य यशोराशि विषये किमपि कथनम् अनावश्यकम् इव प्रतिभाति। हर्षचरिते बाणभट्टकृत कालिदास कविता प्रशस्त्य दर्शनात् सप्तम शताब्द्याः परञ्च महाकवे समयो न भवति। अयं कविः स्वमहाकाव्य खण्डकाव्य नाटकादिभिः निलिख्य विश्वस्य नेत्रेषु ज्योतिः जनयन् सर्वेषाम् उपरि विभाति। किन्तु अयं खेदस्य विषयः अस्ति यत् आधुनिक कविवत् कालिदासः स्वजीवनवृत्तस्य विषये कुत्रापि निजग्रन्थेषु परिचयं न दत्तवान्। स्वविषये सः किमपि न लिखितवान्। कालिदासः इति तस्य नाम को कृतवान् इति न ज्ञातम्। इदं नाम तस्य मातृपित्रे कृतम् आसीत् अथवा सः स्वयमेव नाम स्वीकृतवान्। कालिदासस्य विषये एका कथा प्रचलिता अस्ति यत् कालिदासः काश्यां निवसति स्म। तत्रत्य राज्ञः काशीराजस्य एका सुन्दरी कन्या विद्योत्तमा आसीत्। सा राजपुत्री विविधासु कलासु निपुणा विदुषी च आसीत्। विवाहसमये राजा कृतसङ्कल्पासीत् यत् कोऽपि विद्वान् पुरुषः शास्त्रार्थे तां कन्यां पराजितां कर्तुं प्रभवेत् स एव तस्या वरो भवेत्। विद्वांसः आगतवन्तः किन्तु सर्वे तया पराजिताः। चिरकालपर्यन्तं सम्यक् अन्वेषणेन अपि राजा असमर्थः। राजमन्त्री तया कन्यया सह ईर्ष्याभावं करोति स्म। अतः इदानीं तस्यापकारं कर्तुम् अवसरः आसीत्। एकदा सः गोपैः सह गच्छन्तम् एनम् अल्पमतिं ब्राह्मणकुमारं दृष्ट्वा महता स्नेहेन निजप्रसादे तम् आहूतवान्। बहुमूल्यवस्त्राभरणं तस्मै दत्त्वा कैश्चित् युवकपण्डितैः सह तं राज्ञः पार्श्वे उपस्थितं कृत्वा उक्तवान्, महाराज, एषः विद्वान् अस्ति। सम्यक् सत्कृत्येनं परीक्षितुं भवान्। राजाज्ञया सर्वे राजविद्वांसः तेन सह शास्त्रार्थं कर्तुं समुद्यता भवन्। किन्तु ते सर्वे पण्डितास्तस्य ब्राह्मणकुमारस्य शिष्यैः पराजिता भूवन्। अनन्तरं राजकन्यया ब्राह्मणकुमारस्य परीक्षणम् आवश्यकं नाभूत्। सा तस्य रूपलावण्ये भ्रंशं मोहिता सञ्जाता। शीघ्रमेव तस्या विवाहः महामूर्खेण सह अभवत्। कतिपय दिनाभ्यन्तरमेव तस्य ब्राह्मणकुमारस्य मूर्खता प्रकटिता अभूत्। वधत्रासं दत्त्वा सा राजकुमारी तस्य सर्वं रहस्यं ज्ञातवती। किन्तु विवाह अनन्तरं सा असहाया विवशा च आसीत्। सा तं ब्राह्मणकुमारं कालीदेव्याः उपासनां कर्तुं प्रेरितवती। स कालिदासमन्दिरे गत्वा तद् ध्यानपुरस्सरम् उपविष्ट सञ्जातः। देवी प्रसादेन विलम्बं ज्ञात्वा स स्वशिरं छेदनं कर्तुम् आरभे। तस्य एतादृशी भक्तिभावनां दृढनिश्चयं च दृष्ट्वा देवी प्रसन्ना अभवत्। तस्य शिरसोपरि
वरहस्तं स्थापितवती। तदा आरभ्य स दुर्धर्षो विद्वान् कवि भूत्वा संसारे अस्मिन् कालिदासः नाम्ना महतीं ख्यातिम् अलभत्। कालिदास मन्दिरात् यदा कालिदासो राजकुमार्याः गृहम् आगच्छत् उक्तवान्, अनावृत्तं कपाटं द्वारं देहि। तदा झटिति एव सा पृष्टवती, अस्ति कश्चित् वाग्विशेषः देव्याः प्रसादात्। अधुना तु कालिदास आशुकवि आसीत्, अतः स स्वपत्न्याः प्रश्नवाक्यस्य प्रत्येकं पदं स्वीकृत्य कुमारसम्भवं, मेघदूतं, रघुवंशं च काव्यत्रयं रचितवान्। अस्त्युत्तरस्यां दिशि देवतात्मा कश्चित् कान्ता विरह गुरुणा मेघदूतं, वागर्थाविव सम्पृक्तौ रघुवंशम्। इदानीं कालिदासस्य परिपक्व कवित्व शक्तिं विलक्षण प्रतिभां दृष्ट्वा विद्योतमा नितरां प्रसन्ना जाता। संस्कृत साहित्याकाशे कविरूपेण नाटककाररूपेण च कविकुल शिरोमणेः कालिदासस्य नाम सर्वप्रमुखमस्ति इति सर्वैरभ्युपगम्यते। भारतीयाः पण्डिताः एतं महाकवि शिरोमणि कविकुलगुरु प्रभृतिभिः रूपपदैः स्मरन्ति। कालिदासः शृङ्गार, हास्य, शान्त, करुणादिरसानां प्रयोगं स्वने पुण्येन सम्यक् प्रदर्शितवान्। तस्मिन् काले धर्मव्यवस्था, सामाजिक व्यवस्था, ज्योतिष व्यवस्था, आर्थिक व्यवस्था, राजनय व्यवस्था कीदृशी आसीत् तस्यैव ग्रन्थानां सम्यक् अनुशीलनेन सुस्पष्टं भवति। कालिदासः महाकाव्यं, गीतिकाव्य, रूपकेति त्रिविध काव्यस्य कर्ता आसीत्। महाकाव्य रचनायां महाकाव्य लक्षणं प्रदर्श्य गीतिकाव्य रचनायां मनोहरत्वम् उत्पाद्य नाटकेषु मनोरञ्जकत्वं प्रदर्श्य कविः निजकौशलं, नैपुण्यं, चमत्कारं, वैशिष्ट्यं प्रदर्शयति। कवेः भाव, भाषाशैली, रस परिपाक, अलङ्कार योजनादि सहज सुस्पष्टं चास्ति। दुःखस्य विषयोऽयं यत् भारतीय कविकुलगुरोः कालिदासस्य आविर्भावकालविषये अद्यावधि न किञ्चिदपि निश्चितं विदितम्। कालिदासस्य महाकाव्यं कुमारसम्भवम् इति तस्य प्रथमे श्लोके हिमालयस्य वर्णनम् अस्ति। अस्त्युत्तरस्यां दिशि देवतात्मा, हिमालयो नाम नगाधिराजः, पूर्वापरोतोयनिधिवघाय, स्थितः पृथिव्या इव मानदण्डः। कालिदासः स्वरचनासु हिमालयं प्रति अधिकाः रुचिः प्रदर्शितवान्। तस्य रचनासु रघुवंशं, कुमारसम्भवं, मेघदूतम् एतानि पद्यात्मक काव्यानि सन्ति। अभिज्ञानशाकुन्तलं, विक्रमोर्वशीयं, मालविकाग्निमित्रं च एतानि त्रीणि नाटकानि सन्ति। संस्कृत साहित्ये गीतिकाव्यं, खण्डकाव्यम्, एकं लघुकाव्यं भवति। कालिदासस्य द्वे गीतिकाव्ये स्तः। मेघदूतं, ऋतुसंहारं च। कविः एतयोः उभयोः काव्ययोः केवलं गानम् एव कृतवान्। मेघदूतं मन्दाक्रान्तौ छन्दसि एवास्ति। ऋतुसंहारं गीतिकाव्ये उपजाति, मालिनी, वंशस्थः, वसन्ततिलका, इन्द्रव्रजा, शार्दूल विक्रीडितं छन्दांसि सन्ति। एते द्वे काव्ये गानमेव अस्ति। मेघदूतम् इत्याख्ये गीतिकाव्ये यक्षेन यदा सन्देशवाहक मेघस्य अलकापुरीं प्रति प्रेषणं भवति तदा वदति, हे मेघ, वायु त्वां मन्दं मन्दं नुदति। मन्दं मन्दं नुदति पवनश्चानुकूलो यथा त्वां, वामश्चायं नदति मधुरं चातकस्ते सगन्धा, गर्भाधान क्षणपरिचया नूनमा बद्धमालाः, सेविष्यन्ते
नयनशुभगं खे भवन्तं बलाकः। नाट्यकाव्यं महाकवे प्रमुखाः तिस्रः नाट्यः कृतयः सन्ति। अभिज्ञानशाकुन्तलं, मालविकाग्निमित्रं, विक्रमोर्वशीयम्। एतयोः सम्पूर्ण अभिज्ञानशाकुन्तलस्य सारं गन्धर्वविवाह आकर्षणं केन्द्रम् अस्ति। दुष्यन्त शकुन्तलायाः सह गन्धर्वविवाहं कृतवान्। शकुन्तला प्रकृतिप्रेमी अस्ति। दुष्यन्तस्य गृहं प्रेषितां शकुन्तलां प्रति महर्षि कण्व इति सम्बोधितवान्। किं सम्बोधितवान्? पातुं न प्रथमं व्यवस्यति जलम् युष्मास्वपीते सूया नादते प्रियमण्डनापि भवतां स्नेहेन या पल्लवम् आद्येवः कुसुमप्रसूति समये यस्य भवत्युत्सवा सेयं याति शकुन्तलापतिगृहम् सर्वैरनुज्ञायताम् सर्वैरनुज्ञायताम्। अद्यत्वे अपि संस्कारयुक्ताः जनाः स्वकन्यां पत्तिगृहं गमनसमये सम्यक् शिक्षां ददति। यथा महर्षि कण्वस्य शकुन्तलां प्रति शिक्षयति। किं शिक्षयति? पश्यन्तु भवन्तः सर्वे। किं कथयति महर्षि कण्वः? वदति यत् शुश्रूषस्व गुरून् कुरु प्रियसखी वृत्तिं सपत्नी जने पत्युर्विप्रकृतापि रोषणतया मा स्म प्रतीपं गमः भूयिष्ठं भव दक्षिणा परिजनी भाग्येष्वनुत्सेकिनी यान्त्येवं गृहिणी पदं युवतयो वामाकुलस्याधया वामाकुलस्याधया। अतः वयं वक्तुं शक्नुमः यत् कालिदासस्य ग्रन्थाः समाजं प्रति सभ्य सन्देशवाहकाः सन्ति। ते सर्वे ग्रन्थाः पठनीयाः इति। इदानीं भवन्तः श्रुतवन्तः वार्ता विषय कालिदास का संस्कृत परिचय और ऐतिहासिक महत्व। वार्ताकार थी डॉक्टर लक्ष्मी भट्ट।